यहाँ पे भुवनेश्वर धरती पानी डाल पानी अरे ठीक है, इसमें डालिए, हम छीन देंगे। सर्व मंगल्य मांगल्य वरुण वरदं स्व नारायण नमस्ते अभिव्यक्ति सिद्ध्यर्थं सर्व विघ्न विनाशाय गणाधिपते नमः। हरि ओम गणनात्वा गणपतिं हवामहे प्रेरणात्वा प्रीतिं हवामहे निधेनात्वा निधिपतिं हवामहे गणपते नमः। गणपति इसमें इसे गणपति वायुप्रागछ ओम वरुणाय नमः। वरुणाय वायुप्रागछ आदित्यादिनमग्रह नमः। आदित्यानमग्रह वायुप्रागछ ओम इंद्राय तत्त्वपारेभ्यो नमः। इंद्रास्त्वं वायुप्रागछ गुरुवस्य ग्रामदेवताय नमः। ग्रामदेवताय वायुप्रागछ इह गच्छे तिष्ठत्राधिष्ठानं गुरु आवाहन संस्थापन सकलगण हृदय शिवेश्वर और एक भोग दीजिए कलश के लिए। गणपत्यादि द्वादशदेवताभ्यो इह गच्छे तिष्ठत्राधिष्ठानं गुरु आवाहन संस्थापन सकलगण हृदय नमः शिवेश्वर शिखावज्र कवचामित्राभ्यां वज्र करदकर पुष्टाभ्यां फल गणपति आसन पादासन नमः। वरुणाय नमः। वरुणाय आसन पादासन नमः। आदित्यादि नमः ग्रहवासन पादासन नमः। इंद्राय दस्त्योपाय नमः। इंद्राय दस्त्योपाय आसन पादासन नमः। भूर्भुवस्व ग्राम देवताय नमः। ग्राम देवतासन पादासन नमः। गणपति अर्घ्यं स्वाहा वरुणाय अर्घ्यं स्वाहा आदित्यानगुरु अर्घ्यं स्वाहा अर्घ्यं स्वाहा ग्राम देवताय अर्घ्यं स्वाहा। ग्राम देवताई पंचामृतन स्नान सुगंधिजन स्नान स्नाव्य गंधम गणपति गंधम वरुणाय गंधम आदित्यानगुरु गंधम इंद्रास्त्वाय गंधम ग्राम देवताई गंधम पुष्पाणि वस वनस्पति रस धूप गंधाय सुमनोहर सान्ध्यवर्ती संयुक्त मणिनांजोजितमया दीपं दीपं स्वाहा ग्राम दीपं स्वाहा दीपार्थे आचमन स्वाहा। एक जगह बाली डाल के उसके ऊपर पानी डाल दीजिए। ओम गणपत्यादि द्वाम श्लोकाय पुष्पाय वस नैवेद्य नमस्कार धर्माय नमः ज्ञानाय नमः भले नमः सूर्याय ब्रह्मणे नमः पितॄणां गणश्चैव तारणं चावुणं जनमुद्रा महामुद्रा विघ्नाटो विहव्यवान् विघ्नव्यालकुल पकड़ी विघ्नव्यालकुल विघ्नानुवरुणो विघ्नेयो विघ्नं।